जयशमदे नमो ह्रस्वाय च महामनाय च नमो बृहदे च वृषीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्रयाय च प्रथमाय च नमः आशवे च अजराय च नमः शीघ्रयाय च शीभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च वरजाय च नमो मध्यमाय च वगल्भाय च नमः जघन्याय च बुद्ध्याय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमो उर्वर्याय च खल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च इक्षाय च नमः श्रमाय च प्रतिश्रमाय च नमः आशुषेनाय च आशुरधाय च नमः शूराय च विन्दते च नमः वर्मिने च वरोचने च नमः बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुम्दुभ्याय च हरण्याय च नमो धृष्टवे च प्रमुषाय च नमो धूताय च प्रहिताय च नमो निषङ्गिने चेषु धिमते च नमस्तीक्ष्णेषवे चायुधने च नमः स्वायुधाय सुधन्वने च नमः श्रुत्याय च पुथ्याय च नमः काट्याय च नीप्याय च नमः सूर्याय सरस्याय च नमो नाब्जाय च वैशन्ताय च नमः कूप्याय च भट्याय नमो वृष्याय च च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय च आदित्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च मास्तुवाय च हरों हर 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 नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे बधाय च दूरे बधाय च नमो अन्ध्रे गानीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आचार्याय च लाभ्याय च नमः शष्प्याय च फेन्याय च नमः सिगत्याय च प्रभाक्याय च नमः इरण्याय च प्रवत्याय च नमः किकुंशलाय च क्षयनाय च नमः कबर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदङ्ग्याय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च शूर्ण्याय च नमः पर्ण्याय च वर्णषड्याय च नमोपगुणमानाय च भिघ्नते च नमः आख्यतते च प्रख्यते च नमो वक्किरिकेभ्यो देवानागुंहृतयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्धत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः द्रापे अन्धस्पदे दरिद्रन्नीलरोहिता येषां पुरुषाणां येषां पशूनां मा वेर्मा रोमो येषां किञ्चनामवतो या देर्द्रशिवातनो शिवा विश्वाः भेषजे शिवा रुद्रस्य भेषजे तया नो मृडजीवसे इमागुं रुद्राय दवसे कवर्दिने क्षेद्वीराय प्रभरामहे मतिं यथा निश्यमसद्विपदे चतुष्पदे विश्वं पुष्टङ्ग्रामे अस्मिन्ननातरम् मृडानोर्द्रोतनो मयस्कृति क्षेद्वीराय नमसाभिधेमते यच्छञ्जयोश्चमुनराय जय पिता ददश्यामतोरुद्रप्रणीतो मानो महान्तमुदमानोर्भगं मानौक्षन्द मुदमानौक्षिदं मानौधेः पितरं मोदमातरं प्रजामानस्तनुमोर्ददीर्जः मानस्तोगेतनये मान आयुषमानो घोषो मानो अश्वेशरीर्जः वीरान् मानोर्द्रभामितोवतीरविश्वन्तो नमसाभिधेमते आराप्ते गोप्नोदपोरुषज्ञे क्षेद्वीराय नमस्मेते अस्तु रक्षाजनादिशरेव ब्रोक्यधा जनः शर्म यच्छद्विपरः आह स्वहेश्वरङ्गर्तसुरञ्जवानं मृगन्नभ्योपहत्तमुग्रं मृडाजरित्रेर्द्रस्तवानो अन्यं दे अस्मन्यो वन्तु सेना आह परिणोर्द्रस्य हेतर्वणस्तुवृत्तेश्वधर्मजनघायोः अवस्थिरामगवद्भस्तनुष्वमेध्वस्तोकाय तनयाय मणयां मेढष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधं निधाय कृतिं वसान आचर पिनाकं बिभ्रवागहिं विकृत विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगं हेतयोऽन्यमस्मन्यो वन्दुताः सहस्राणि सहस्रदा बाहवोस्तव हेतयः तासामीशानो भगवः पराचीनां खाकृते सहस्राणि सहस्रशो ये रुद्रादिभूम्यां तेषागं सहस्रयोजने मधन्वानि जन्मसे अस्मिन् महत्यर्नवे दर्क्षे भवाधि नीलग्रीवाश्रितगण्डा आशीर्वादः क्षमाचराः नीलग्रीवाश्रितगण्डादिभगो रुद्रापश्रिताः ये वृक्षे तस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कपर्दिनः ये अन्येषु विद्यन्ते पात्रेषु भोजनानो ये पथामृतरक्षेलभृतायुज्युतः ये तीर्थानि प्रजन्ति सुखावन्तो निषङ्गिनः य एतावन्दश्च भूयागुन्दश्च दिशो रुद्रापितस्थिरे तेषागुन्दहस्रयोजने वधन्वानि जन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये दर्क्षे ये दिवेशामन्नं वादो वर्षमिषवस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रदेशे दशोदेशेर्दशोर्ध्वास्तेभ्यो
नमस्ते नो मृडयं तुदें दुष्मोश्च नो द्वेष्टितं भोजं भे दधामि त्रयम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् गुरुवारुकमिव बन्धनां मृत्योर्मुक्षीयमामृता आदो यो रुद्रो अग्नो यो अप्सुयवोषधेषु यो रुद्रो विश्वा भुवनावेश तस्मै रुद्राय नमो अस्तु एते सहस्रमैदं पाशा मृत्यो मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थिरसुरुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युन्मे पाहि सदा शिवो अग्ना विष्णु सजोजसे मामर्धन्तु वाङ्गिरः युम्नैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयदिश्च मे प्रसिदिश्च मे धीतिश्च मे कृतश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे बाणश्च मे ज्ञानश्च मे सुश्च मे चित्तञ्च मे आधेदञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मे ओजश्च मे दाश्च मे आयुश्च मे जराज मे आत्मा च मे धनुश्च मे शर्म च मे वर्म च मे अङ्गानि च मे स्थानि च मे परोगंसि च मे शरीराणि च मे ज्येष्ठ्यं च मे आधिपत्यं च मे मन्युश्च मे भावश्च मे मश्च मे म्भश्च मे जयमा च मे महिमा च मे परिमा च मे प्रतिमा च मे वृष्मा च मे द्राघ्वया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वसश्च मे दिशश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपदं च मे अर्धं च मे अर्धिश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे शञ्च मे मयश्च मे प्रियं च मे कामश्च मे कामश्च मे सोमनश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यमता च मे धत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महच्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे सीरं च मे लयश्च मे अर्धं च मे अमृतं च मे क्ष्मं च मे नामयश्च मे जीवादिश्च मे दीर्घायुक्तं च मे नमित्रं च मे भयं च मे सुगं च मे शेणं च मे सूषा च मे सुधिनं च मे ऊर्च मे सुनृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सग्भिश्च मे सपेदिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रं च मे औद्भिद्यं च मे रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभुजा मे प्रभु च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णधरं च मे क्षुतिश्च मे कूजवाश्च मे अन्नं च मे क्षुश्च मे बृहेयश्च मे यवाश्च मे मासाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियंगवश्च मे नवश्च मे श्यामागाश्च मे नीवाराश्च मे अश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिगदाश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे शीशं च मे प्रभुश्च मे श्यामं च मे लोहं च मे अग्निश्च मे आवश्च मे वीरुधश्च मे वोषधयश्च मे कृष्णपत्यं च मे कृष्णपत्यं च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्तां वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मे एमश्च मे इतिश्च मे गतिश्च मे अग्निश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविता च मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च मे पूषा च मे इन्द्रश्च मे बृहस्पतिश्च मे इन्द्रश्च मे मित्रश्च मे इन्द्रश्च मे वरुणश्च मे इन्द्रश्च मे त्वष्टा च मे इन्द्रश्च मे धाता च मे इन्द्रश्च मे विष्णुश्च मे इन्द्रश्च मे अश्विनौ च मे इन्द्रश्च मे मरुतश्च मे इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च मे इन्द्रश्च मे अन्तरिक्षं च मे इन्द्रश्च मे द्यौश्च मे इन्द्रश्च मे दिशश्च मे इन्द्रश्च मे मूर्धा च मे इन्द्रश्च मे प्रजापतिश्च मे इन्द्रश्च मे अगुंदुश्च मे रश्मिश्च मे दाभ्यश्च मेधिपतिश्च मे उपागुंदुश्च मे अन्तर्जामश्च मे इन्द्रव यवश्च मे मैत्रा वरुणश्च मे आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे अदुग्रहाश्च मे दिग्राह्याश्च मे इन्द्राज्ञश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे माहेन्द्रश्च मे आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे वाप्नेपदश्च मे हारयोजनश्च मे युध्मश्च मे बर्हिश्च मे वेदिश्च मे धृष्णियाश्च मे सृजश्च मे जमसाश्च मे ग्रावानश्च मे स्वरवश्च मे उपरवाश्च मे द्विजवने च मे द्रोणकलहश्च मे वायुव्यानि च मे पूतभृच्च मे आधवनीयश्च मे आग्नेयेब्धं च मे हविर्धानं च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे पचदाश्च मे वभृतश्च मे स्वगागारश्च मे अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दितिश्च मे द्यौश्च मे शिक्वरीरङ्गुलयो
दिशश्च मे यज्ञेन कल्पन्तामृच्च मे सामच मे स्तोमश्च मे जुश्च मे दीक्षा च मे तपश्च मे अर्जुश्च मे मृतञ्च मे होरात्रयोर्वृष्ट्या बृहद्रथं धरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रियविश्च मे त्रियवे च मे दित्यवाच्च मे दित्योहि च मे पञ्जाविश्च मे पञ्जावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे दुर्जवाच्च मे दुर्जोहि च मे पष्ठवाच्च मे पष्ठोहि च मे उक्षा च मे वशा च मार्धवश्च मे वेहश्च मे निर्वाञ्च मे धेनुश्च मे आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् पानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् श्रोत्रम् यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाक् यज्ञेन कल्पताम् मात्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एकाच मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रथमश्च पिजश्च कृतश्च शुभश्च मूर्धाव्यश्नियश्चान्द्यायनश्चान्द्यश्च भौवनश्च भुवनश्चाधिपतिश्च इडादेवहोर्मनुर्यज्ञने बृहस्पतिरुत्थ मदानि शगुंसि यद्विश्वे देवाः सूक्तवाच पृथिवीमादर् मामाहि गुंसेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्याचकं दुःश्रूषेण्याम् मनुष्येभ्यस्तम्मा देवा अवन्दो शोभायै पितरो न मदन्दो ओम शान्तिः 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 ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शान्तिः शान्तिः शान्तिः।